कवचं सर्वसिद्धिकरं प्रिये। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मानवो जपेत्। अज्ञात्वा कवचं देवी गणेशस्य मानवो जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। पातु प्रमोदस्य शिखोपरि। सम्मोदो भूयुगे पातु भ्रूमध्ये च गणाधिपः। गणक्रीडो नेत्रयुगम् नासिकां च गणनायकः। गणक्रीडान्वितः पातु वदनं सर्वसिद्धये। जीवां च सुमुखः पातु जीवाञ्च दुर्मुखः सदा। विघ्नेशो हृदयं पातु विघ्ननाथस्य वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नहर्ता च उदरम् विघ्नहर्ता च लिङ्गकम्। देशम् एकदन्तो नितम्बकम्। लम्बोदरः सदा पातु भूयदेशम् ममारुणः। ज्ञानरत्नोपवीतिमा पातु पादयुगम् सदा। व्यापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हरिद्रः सर्वदा पातु सर्वाङ्गं गणनायकः। हरिद्रः सर्वदा पातु सर्वाङ्गं गणनायकः। यैदं पठेत् नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पत्प्रदं साक्षात् सर्वशत्रुक्षयङ्करम्। ग्रहपीडा ज्वरारोगाः सर्वे गुह्यकादयः। पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति त्रैलोक्ये महेश कवचेन च। हरिद्रस्य माहेशं कवचं चैव भूत